त्यहाँ पनि पानी हाल्दा तप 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 छास है। अछयामि वामाछेदीनं यतायतं प्रियावसुतं नामा स्वस्तो विपर्णा प्रतिष्ठाते बोयतं हरि वामा सरस्वतेन तं लक्ष्मी सरस्वतं रात्रे प्रसाने छत्राणि तं रूपाणि दैत्रीं नमः तमं चित्राणि सर्वलोकानसं वानं एतायतनं पवित्र पवित्रोणतं समगतं नमः स्मरणं पुनरेकाच्य परमातु भे नमः पुनरेकाच्य पनातु पनातु वामेयन्त्रं पृथिवी धर्ता लोका देवी धर्ता पृथ्वी धर्ता यतमेतधारणं पृथितासनं पवित्रो पवित्रो नामं सवित्रमं प्रसन्ना पवित्रे नाम पवित्रे नाम सूर्यामि तस्य पवित्रं पवित्रं पद्यसमिते च कायं पूज्यता कायनकं नमः वामं प्रतिते नाम चन्दनं पवित्र पापनाशनम् आपस्य हरते नितलसि वसतु सर्वदा। ल बसन्ते हाल्दै त्यसमा हात धो, त्यही बसाल्छ। अब हात पकाल, हल्ला हात पकाल अलिकति।